तया परयोपेता तेमे यक्त तमामताह यत्वक्षर निद्यश्यं अव्यक्तं परिपास्ते सर्वत्रक्वं चिंतंच कोटस्तम चलंदुवं सन्नियं यंजे ग्रामं सर्वत्र संबुद्धयः ते प्राप्नुवन्ति मामेवा सर्वभूत हितेरताः क्लेशोत्कतरस्तेषाम् अव्यक्तासक्तचेतसाम् अव्यक्ता हि गतदुःखं देहवद्भिरवाप्यते यत् सर्वाणि कर्माणि मैशून्यस्मत्पराः अनन्येन योगेन मान्ध्यान्तुपासते तेषामहं समुद्धत्ता मृत्युसंसारसागरात् भवामनाचरात् पार्धामय्यावेशचेतसां मय्येव मनादत्सा मयि बुद्धिं निवेशय निवशिष्यसि मय्येव अतोद्धं न संशयः अवचित्तं समाधातुं न शक्नोषि मणिस्थिरम् अभ्यासयोगेन ततो मामिच्छात्तं धनञ्जय मदद्मपि कर्माणि कुर्वन् सिद्धिमाप्स्यसि अदैतादप्यशक्तोऽसि कर्तुं मध्योगमासदा सर्वकर्मफलत्यागः ततः कुर्यातात्मवान् श्रेयो हि ज्ञानमभ्यासात् ज्ञानाध्यानं विशिष्यते ज्ञानात् कर्मफलत्यागः त्यागाच्छान्तिरन्तरम् अद्वेष्टा सर्वभूतानां मैत्रकर्णे एव च निर्ममो निरहङ्कारः समदुःखसुखक्षमी सन्तुष्टश्च ततं योगी यतात्मा दृढनिश्चयः मय्यर्पितमनोबुद्धियो मद्भक्तसमेप्रियः यो न हृष्यति न द्वेष्टे न शोचति न काङ्क्षति शुभाशुभपरित्यागी भक्तिमान्यसमेप्रियः समस्यत्वचमित्रे च तदा मानवमानयोः शीतोष्णसुखदुःखेषु समस्सङ्गविरुद्धितः तुल्यनिन्दास्तु तिर्मौनि सन्तुष्टो ये अनकेनचित् अनिकेतस्तिर्मतिर्भक्तिमान्मे अपि यो नरः हेतु धर्म्यामृतमिदं यथोक्तं परूपास्ते श्रद्धानामत्परमा भक्तास्ते ते मे प्रियाः ॐ तत्सदिति श्रीमद्भगवद्गीतासूपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे भक्तियोगो नाम द्वादशोऽध्यायः हरिः ॐ श्रीकृष्णपरब्रह्मणे नमः श्रीमद्भगवद्गीता अधः त्रयोदशोऽध्यायः क्षत्रक्षत्रज्ञ